परिश्रान्तं समरे चिन्तया स्थितं रावणं चाहतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीं वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येषः तेजस्वी रश्मिभावनः येष देवासुरगणान् लोकान् पाति गवस्तिभिः येष ब्रह्मा च विष्णु च शिवस्कन्द प्रजापतिः महेन्द्रो धनकालो यमः सोमो ह्यपाम्पतिः पितरो वसवसाद्या यश्विनो मरुतो मनुः वायुर्वनी प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगपूषा गभस्तिमान् सुवर्णसदृशोभानो हिरण्यरेता दिवाकरः हरितश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मन्थनशम्भुस्त्वष्टा मार्ताण्डरांशुमान् हिरण्यगर्भः शिशिरः स्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खशिशिरनाशनः व्योमनाथस्तमो भेदी दिग्गजुस्सामुकारः घनवृष्टिकृपां मित्रो हृद्यवीथि नवङ्गमः आतपे मण्डलिमृत्युः पिङ्गलः सर्वदामनः कवि विश्वो महातेज रक्तसर्वभवोद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मनि नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानच्युतेशाय सूर्याय दित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय विदुषे नमः तमोज्ञाय हिमज्ञाय शत्रुज्ञायामितात्मने कृतघ्नज्ञाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय ध्वनये विश्वकर्मणे नमस्तमोऽभिनिज्ञाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदैव सृजति प्रभुः आयत्येष तपत्येष वर्षत्येष गभस्तिभिः येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः येष एवाग्निहोत्रं च फलं चैवा
सहस्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिं ये तत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगामार्च यथागतं ये तश्चुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः यथा भवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिनाचुम्याशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतम् सर्वयत्नेन महता वदे तस्य धृतोऽभवत् अथ रविरवदनिरीक्ष्य रामं मुदितमनाः परमं प्रहृष्ट्यमानः निशिचरपति समक्षं विदित्वा सुरगण मध्यगतो वचस्त्वरे